वेल्कम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थित राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति वैयाकरण सिद्धान्त लघुमञ्जूषां समाश्रिते पञ्चदशं पत्रं वर्तते। तत्र षष्ठ्यर्थ विचारः अद्य आरभ्यते। अद्यतन पाठः अस्ति षष्ठ्यर्थ विचारे नव्यमत निरूपणं तन्निराकरणं च इति। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा प्रस्तावना, उपोद्घातः, नव्यमतरीत्या शेषषष्ठ्यर्थ विचारः, नव्यानाम् आशय निरूपणं, गदाधरमत निराकरणं, प्राचीनमतरीत्या शेषषष्ठ्यर्थ विचारः, अत्र वाक्यपदीयकारवचन प्रामाण्यं, श्रुतायां क्रियायां षष्ठी यथा मातुः स्मरति, अश्रुतायां क्रियायां षष्ठी यथा राज्ञः पुरुषः, पर्वतस्य वृक्षाः इति प्रयोग निराकरणं पाठस्य सारः इत्येवमाद्याः अंशाः अद्यतनपाठे विचार्यन्ते। प्रस्तावनारूपेण किञ्चिदिव अत्र उच्यते। अतीतेषु पञ्चदशसु पाठेषु पञ्चमी विभक्त्यर्थः विचारितः। ध्रुवमपाये अपादानम् इत्यारभ्य भुवः प्रभवः इति सूत्रं यावत् अष्टानाम् अपादानसंज्ञाविधायकानां विचारः कृतः। तत्र आद्येनैव अर्थात् ध्रुवमपाये अपादानमिति सूत्रेणैव अभीष्टे अर्थे सिद्धे सति भीत्रार्थानां भयहेतुः इत्यारभ्य यानि सप्त सूत्राणि सन्ति तेषां सूत्राणां प्रत्याख्यानप्रकारः प्रदर्शितः। तदनन्तरं ल्यब्लोपे कर्मण्यधिकरणे च इत्यारभ्य वार्तिकचतुष्टयेन पञ्चमी विधानं कृतं, किन्तु अत्रापि पञ्चमी प्रकारान्तरेण साधयितुं शक्यते इति हेतोः इमानि चत्वारिपि वार्तिकानि प्रत्याख्यातानि भगवता भाष्यकृता। सः प्रत्याख्यानप्रकारोऽपि अतीतपाठे विचारितः। प्रकृतपाठसम्बद्धतया उपोद्घातरूपेण किञ्चिदुच्यते। षष्ठीशेषे इति सूत्रेण राज्ञः पुरुषः इत्यादौ शेषे षष्ठी विधीयते। तत्र षष्ठीविभक्त्यर्थः कः इत्यत्र नव्यानां मते सम्बन्धसामान्यं सम्बन्धविशेषश्च अर्थः इत्युक्तम्। एवं स्थिते प्राचीनानां मते तु सम्बन्धः क्रियाकारकभावमूलकः एव इति निरूप्यते। एवं श्रुतायाम् अश्रुतायां च क्रियायां सम्बन्धः अस्त्येव इति निरूपणम्। राज्ञः पुरुषः इत्यादौ राजा कर्ता पुरुषः सम्प्रदानमिति अत्रापि या षष्ठी सा षष्ठी क्रियाकारकभावमूलिका एव इति निरूपणं। तदनन्तरं नव्यमतनिराकरणपूर्वकं प्राचीनमते एव नागेशोपाध्यायस्य सम्मतिः इत्येवमाद्याः अस्मिन् पाठे निरूप्यन्ते। सम्प्रति लघुमञ्जूषायां पङ्क्तयः एवं सन्ति। षष्ठ्यर्थः सम्बन्धत्वेन तत्तद्रूपेण च स्वस्वामिभावादिः सम्बन्धः। सम्बन्धत्वेन क्रियाकारकभावश्च। अतएव अनेकसम्बन्धसत्त्वेपि स्वत्वादिविशेषतात्पर्येण
चैत्रस्य नेदं वासः इति प्रयोज्यते। अत एव 100 षष्ठ्यर्थाः इति षष्ठीस्थानयोगा इति सूत्रस्थं भाष्यं संगच्छते। द्वितीयादितश्च क्रियाकारकभावस्य तत्तद्रूपेणैव बोधः तथैव अनुभवात्। मातुः स्मरति इत्यादौ च तत्तद्रूपेण बोधे द्वितीयादीनां बाधिकानां सत्वात् संबन्धत्वेनैव बोधः मातृसंबन्धिस्मरणम् इति नव्याः इति। सम्प्रति नव्यानाम् आशयः विस्तरेण उच्चार्यते। स्वस्वामिभावादिः सम्बन्धः क्रियाकारकभावश्च षष्ठ्यर्थः। षष्ठीशेषे इति सूत्रे षष्ठ्याः सम्बन्धत्वेन स्वस्वामिभावादिः सम्बन्धः अर्थः। पुनः श्रूयतां, नाम राज्ञः पुरुषः इत्यादौ या षष्ठीविभक्तिः श्रूयते तस्याः षष्ठ्याः सम्बन्धत्वेन स्वस्वामिभावादिः सम्बन्धः अर्थः। स्वत्वादि विशेषसम्बन्धरूपेणापि सम्बन्धः अर्थः इति निरूप्यते। सामान्यरूपेण विशेषरूपेण वा स्वत्वादिसम्बन्धः द्वितीयादिभिः विभक्तिभिः नाभिधीयते। अतः तेन रूपेण तस्य शेषत्वं। किं नाम शेषत्वम् इत्युक्ते एतादृश। अतः लक्ष्यानुसारेण उभयं प्रतीयते। नाम क्वचित् सम्बन्धविशेषः प्रतीयते, क्वचित् सम्बन्धसामान्यञ्च प्रतीयते। ज्ञोविदर्थस्य करणे इति सूत्रम्। अत्र ज्ञाधातोः प्रयोगे सति कीदृशज्ञाधातोः अविदर्थस्य नाम ज्ञा अवबोधने इति धातुः नाम बुद्ध्यर्थकः। तद्भिन्नार्थकः यः ज्ञाधातुः वर्तते तत् योगे करणे षष्ठीविभक्तिर्विधीयते। सम्प्रति अनेन सूत्रेण अर्थात् ज्ञोविदर्थस्य करणे इति सूत्रेण विहिता या षष्ठी तस्याः षष्ठ्याः सम्बन्धत्वेन क्रियाकारकभावः अर्थः। यथा सर्पिषो जानीते मातुः स्मरति। सर्पिषो जानीति इत्यत्र ज्ञाधातोः प्रयोगः अस्ति। अयञ्च ज्ञाधातुः ज्ञानार्थकः अत्र नास्ति। इति हेतोः अविदर्थस्य करणे षष्ठीविभक्तिर्विधीयते। सर्पिषः षष्ठी जानीते। एवमेव अधिगर्थदयेषां कर्मणि इति सूत्रम्। नाम अधिगर्थदया ईश। अधिगर्थ इत्युक्ते अधीत्युपसर्गपूर्वक इक् धातोः कः अर्थः इत्युक्ते स्मरणमित्यर्थः। एवं दया धातोः प्रयोगे ईश धातोः प्रयोगे च कर्मणि षष्ठीविभक्तिर्विधीयते। यथा मातुः स्मरति। अत्रापि सम्बन्धत्वेन क्रियाकारकभावः षष्ठ्याः अर्थः। अत्र कर्मत्वादिरूपेण सम्बन्धेन भाने तु द्वितीया विभक्तिः प्रवर्तते। यथा सर्पिषा जानीते मातुः स्मरति इत्येवं रीत्या। अत्र विशेषरूपेण सम्बन्धस्य षष्ठ्यर्थत्वे मानं किम् इत्युक्ते कश्चन प्रयोगः चैत्रस्य नेदं वासः इति वर्तते। नाम परकीयं वस्त्रं करेण कश्चन धत्ते। कः? चैत्रः। तदा इदं वासः चैत्रसम्बन्धि वा इति केनचित् प्रश्नः कृतः। चैत्रः यद्यपि वस्त्रं धत्ते किन्तु न तत् तस्य स्वम् इत्येवं लौकिकः व्यवहारः अस्ति।
नाम अयं व्यवहारः किं सूचयति इत्युक्ते विशेषरूपेण सम्बन्धस्य षष्ठ्यर्थत्वे मानं सामान्यरूपेण सम्बन्धस्य षष्ठ्यर्थत्वे तु सः प्रयोगः न स्यात्। कुतः इत्युक्ते चैत्रस्य इदं वस्त्रं स्वं भवति वा न वा, किन्तु चैत्रस्य सकाशे येन केनचित् सम्बन्धेन अस्ति एव इति हेतोः षष्ठीविभक्तिः स्यात्, किन्तु चैत्रस्य न इदं वासः इति प्रयोगः न स्यात्, किन्तु अयं प्रयोगः अस्त्येवेति हेतोः विशेषरूपेण सम्बन्धस्य षष्ठ्यर्थः प्रतीयते इति बोध्यते। अत्र चैत्रस्य नेदं वासः इति प्रयोगे वासः इति शब्दः प्रयुक्तः। अत्र वासः नाम निवासः इति नार्थः, नाम वसनिवासे इत्यस्मात् धातोः निष्पन्नः शब्दः अयं नास्ति, किन्तु वस आच्छादने इति। अत एव वस्त्रमाच्छादनं वासश्चेलं वसनमं शुकम् इति अमरकोशः। नाम वासः वाससि वासांसि इति सान्तक्लीभ्यः अयं शब्दः भवति। अत एव वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि इति भगवद्गीतायामपि वासः इति वस्त्रवाचकः शब्दः सकारान्त नपुंसकलिङ्गः स एव अत्रापि। कुत्र? चैत्रस्य नेदं वासः इति। अत्र वस आच्छादने इत्यस्मात् धातोः आदादिकात् वसेरण्णित् इति उणादिसूत्रेण असुन् प्रत्ययः भवति। उकारणकार अणुबन्धलोपे वस् अस् प्रत्ययस्य णित्वमुक्तं तेन अत उपधाया सूत्रेण उपधायः आकारस्य वृद्धिर्भवति, तेन वास् अस् वासस् ऋत्विसर्गे च वासः इति। सम्बन्धप्रतीतौ षष्ठी स्थाने योगायसूत्रं मानम्। अत्र चैत्रस्य नेदं वासः इत्यत्र वा भवतु, राज्ञः पुरुष इत्यत्र वा भवतु, यत्र सम्बन्धः प्रतीयते तत्र षष्ठी स्थाने सूत्रम् अत्र प्रमाणं भवति। कथम् इति चेत् तत्र भाष्ये कस्मिंश्चित् प्रसङ्गे एकशतं षष्ठ्यर्थाः इक इत्युच्चारितायां सर्वेऽपि ते प्राप्नुवन्ति तन्नेष्टम् इत्युक्तम्। इको यणचीति सूत्रम् अत्र इकः इति षष्ठ्यन्तं पदं वर्तते। इकः इत्युच्चारितायां सर्वेऽपि एकशतं षष्ठ्यर्थाः प्राप्नुवन्ति। कुतः इत्युक्ते षष्ठीविभक्तेः एकशतम् अर्थाः सन्ति इति हेतोः इकः इति यदा उच्चारितं ते सर्वेऽप्यर्थाः प्राप्नुवन्ति, किन्तु एक एव अर्थः अत्र इष्टः, इतरे अर्थाः नेष्टाः। स्थानपदार्थनिरूपितसम्बन्धार्थकत्वमेव व्याकरणे षष्ठ्यर्थः। इतरे अर्थाः सन्तु नाम, किन्तु व्याकरणसूत्रेषु यत्र यत्र षष्ठीविभक्तिं पदं श्रूयते तत्र सर्वत्रापि स्थानपदार्थनिरूपितसम्बन्धार्थ एव तत्र इष्टः। सम्बन्धानाम् अनेकत्वे भाष्यकार तात्पर्यं। नाम एकशतं षष्ठ्यर्थाः इत्युक्ते एतावन्तः एव इति न, सम्बन्धाः अनेकविधाः सन्ति इति कथने भाष्यकारणं तात्पर्यम्। अत एव एकशतं षष्ठ्यर्थाः इत्युक्त्वा अग्रे तैरे उक्तं यावन्तो वा इति। सम्बन्धानां सम्बन्धत्वेनैव भाने तु विशेष अनवगमात् भाष्यम् असङ्गतं स्यात्। अतः सम्बन्धः अत्र द्वेधा भासते इत्यत्र प्रमाणमिदं भवति। अत्र गदाधरभट्टाचार्याः चैत्रस्य द्रव्यं चैत्रस्य हस्तः इत्यादौ स्वत्वनिरूपित अवयवत्वादीनां सम्बन्धत्वेनैव षष्ठ्यर्थता न तु विशिष्य शक्त्यानन्द्यप्रसङ्गात्।
संयोगादिसम्बन्धः सत्त्वेऽपि चैत्रस्य नेदं वासः इत्यादौ स्वत्वादिसम्बन्धविशेष अभावबोधतात्पर्येण यत्र नय तत्र षष्ठ्याः लक्षणैव इति। तेषाम् आशयः कः इत्युक्ते चैत्रस्य द्रव्यं चैत्रस्य हस्तः इत्येवं यत्र यत्र षष्ठीविभक्त्यन्तः प्रयोगः दृश्यते स्वत्वनिरूपित अवयवत्वादीनां चैत्रस्य हस्तः इत्येवम् सम्बन्धत्वेनैव षष्ठ्यर्थः प्रतीयते विशिष्य षष्ठ्यर्थः न प्रतीयते। कुतः इत्युक्ते शक्त्यानन्त्यप्रसङ्गात् नाम चैत्रस्य द्रव्यम् इत्यत्र षष्ठ्यर्थः अन्यः चैत्रस्य हस्तः इत्यत्र षष्ठ्यर्थः अन्यः इत्युक्ते शक्तीनाम् आनन्त्यप्रसङ्गात् सम्बन्धत्वेनैव षष्ठ्यर्थः प्रतीयते न विशिष्य। भवतु तर्हि चैत्रस्य नेदं वासः इत्यत्र संयोगः सम्बन्धः इति सर्वेषाम् अनुभवः अस्ति किल इति चेत् तत्र स्वत्वादिसम्बन्धविशेषाभावबोधतात्पर्येण यत्र नै तत्र षष्ठ्याः लक्षणा नाम लक्षणया तत्र संयोगादिसम्बन्धः प्रतीयते न तु शक्त्या इति तेषां मतम्। अत्र सम्बन्धत्वेनैव सम्बन्धः षष्ठ्या प्रतीयते न तु विशिष्य इति गदाधरमहाशयेन यदुक्तं तत् निराकृतं श्रीमता नागेशोपाध्यायेन। विशिष्य सम्बन्धस्य भाष्यसम्मतत्वेन पूर्वमुक्तं षष्ठीस्थानयोगसूत्रे भाष्ये एकशतं षष्ठ्यर्थाः यावन्तो वा ते सर्वेप्यर्थाः तत्र षष्ठ्यामुच्चारतायां प्राप्नुवन्ति इत्यनेन विशिष्य सम्बन्धः इति भाष्यसम्मत इति हेतोः शक्त्यानन्त्यगौरवस्य अदोषात्। यतोहि भगवता पञ्चदशिना स्पष्टं सर्वेष्वपि अर्थेषु शक्तिः अङ्गीकृता, अतः गदाधरवचनानुसारेण अत्र शक्त्यानन्त्यप्रसङ्गः इत्याख्यः दोषः अस्माकं मते नास्ति। किञ्च चैत्रस्य नेदं वासः इत्यत्र कथं षष्ठीविभक्तेः सम्बन्धविशेषे प्रयोगः इत्युक्ते तैः किमुक्तं लक्षणया इति। नागेशोपाध्यायः वदन्ति सुब्विभक्तौ न लक्षणा इति ऊर्ध्वानां व्यवहारः अस्ति, अतः अत्र लक्षण आश्रयितुं न शक्यते, अतः गदाधरवचनम् ऊर्ध्वव्यवहारविरुद्धमेव इति। तदुपरि गदाधरस्य आशयः एवं भवति, भोः एकविभक्त्यर्थे अपरविभक्तेः लक्षणा नास्ति इत्येव अर्थः। कस्य सुब्विभक्तौ न लक्षणा इति नियमस्य कः अर्थः इत्युक्ते एकविभक्त्यर्थे नाम कस्याश्चित् विभक्तेः यो अर्थः वर्तते तस्मिन् अर्थे अपरस्याः विभक्तेः प्रयोगः न कर्तव्यः तत्र लक्षणा न इत्येव अर्थः इति वयं वदामः। इत्युक्ते तद्रीत्या अर्थस्य संकोचे प्रमाणं किमपि नास्ति, अतः गदाधरोक्तं न युज्यतेव। षष्ठीविभक्तिः यत्र श्रूयते तत्र केवलं सम्बन्धत्वेन सम्बन्धः इति नार्थः। क्वचित् सम्बन्धत्वेन सम्बन्धः भवति, क्वचित् विशिष्यापि सम्बन्धस्य प्रतीतिः भवत्येव इति नागेशोपाध्यायस्य आशयः। सम्प्रति प्रश्नः भवति, भोः मातुः स्मरणम् अथवा मातुः स्मरति इत्यादौ कर्मत्वेन बोधः इष्टः, किन्तु भवद्भिः किमुक्तं सम्बन्धत्वेन तत्र बोधः भवति इति कथम् इति चेत् सम्यक् श्रूयताम्। अस्माकमपि कर्मत्वेनापि बोधः इष्टः, सम्बन्धत्वेनापि बोधः इष्टः। तत्र कर्मत्वेन बोधः यदा इष्टः तदानीं मातरं स्मरति, नाम कर्तुरीप्सिततमं कर्म इति सूत्रेण मातुः कर्मसंज्ञा तेन कर्मणि द्वितीया इति सूत्रेण द्वितीया भक्तिर्भवति, अतः कर्मत्वेन बोधे तु द्वितीया भक्तिरेव। यदि सम्बन्धत्वेन बोधः इष्टः तर्हि मातुः स्मरति इत्येवं षष्ठी विभक्तिरेव इति व्यवस्था कृता।
एवमेव सर्पिषा जानीते इति तृतीयाविभक्त्यन्तप्रयोगे भवति। कदा? कारणत्वेनैव बोधः यदा इष्टः तदानीं सर्पिः पदार्थस्य साधकतमं करणमिति सूत्रेण करणसंज्ञा वर्तते इति हेतोः तृतीयाविभक्तिर्भवति। करणे तेन सर्पिषा जानीते। कदा? कारणत्वेन बोधः यदा इष्टः। तत्र सम्बन्धत्वेन बोधः इष्टश्चेत् पूर्वमुक्तया रीत्या षष्ठीविभक्तौ सर्पिषः जानीते इति प्रयोगोऽपि भवति। एवञ्च किं जातम् इत्युक्ते कर्मत्वादिना बोधे षष्ठ्याः बाधकत्वेन द्वितीयादयः विभक्तयः प्रवर्तन्ते। नाम यत्र कर्मत्वेनैव बोधः इष्टः, यत्र करणत्वेनैव बोधः इष्टः, यत्र अधिकरणत्वेनैव बोधः इष्टः, तादृशेषु स्थलेषु षष्ठीं बाधित्वा कर्मणि द्वितीया, करणे तृतीया, अधिकरणे सप्तमी इति प्रवर्तते। यत्र तु सम्बन्धत्वेनैव बोधः इष्टः तदानीं तु षष्ठी। एतावता मातृकर्मकं स्मरणम् इति भवति। मातरं स्मरति इत्यत्र, मातुः स्मरति इत्यत्र तु मातृसम्बन्धि स्मरणम्। एवमेव सर्पिषा जानीते इत्यत्र सर्पिः करणकं ज्ञानम् इति, यत्र तु षष्ठीविभक्तिः तदानीं सर्पिः सम्बन्धि ज्ञानम् इत्यामरीत्या बोधः भवति इति। अनया रीत्या नव्यमते सामान्यरूपेण विशेषरूपेण च सम्बन्धः षष्ठ्यर्थः इत्येव। सम्बन्धस्य क्रियाकारकभावमूलकत्वं तु एतेषां मते नैव अस्ति। एतावत् एतेषां सारः कः इत्युक्ते सम्बन्धः क्वचित् सामान्यरूपेण भासते, क्वचित् विशेषरूपेण च भासते इत्येकः अंशः। द्वितीयः अंशः सम्बन्धः क्रियाकारकभावमूलकः नैव भवति इति च एतेषाम् आशयः। सम्प्रति प्राचीनमतरीत्या षष्ठ्यर्थः विचार्यते। एतावत्पर्यन्तं नवीनानां मते षष्ठ्यर्थः यः अस्माभिः प्रोक्तः तन्निराकरणपूर्वकं प्राचीनैः स्वीयः षष्ठ्यर्थः विचार्यते। प्राञ्चस्तु अत्र क्रियाकारकभावमूलकं विशेषणत्वरूपं विषयत्वमेव निमित्तत्वेवमेव तत्वेन सम्बन्धत्वेन वा विवक्षितम्। अतएव हरिणा सम्बन्धः कारकेभ्योऽन्यः क्रियाकारकपूर्वकः श्रुतायाम् अश्रुतायां वा क्रियायामभिधीयते इत्युक्तम्। क्रियाकारकभावपूर्वकत्वमेव सम्बन्धस्य उक्तम्। क्रियाकारकसम्बन्धः कारणं, शब्दसम्बन्धस्तु फलभूतः। यथा राज्ञः पुरुषः इत्यतः राजपुरुषौ कर्तृसम्प्रदानरूपौ अभूतां। राजा पुरुषाय ददातीति तन्मूलकस्वस्वामिभावप्रतीतौ कर्त्रादिविशेषरूपता अनवगमः। कारकशब्देन च श्लोके करणत्वादिशक्तयः उच्यन्ते इत्येतावत् पर्यन्तं मञ्जूषाकारणं प्राचीनमतरीत्या मञ्जूषायां षष्ठ्यर्थः विचारितः। अस्य विवरणं दीयते। अत्रापि इत्युक्ते अधिगर्थदयेषां कर्मणि ज्ञोविदर्थस्य करणे इत्यादिषु सूत्रेषु क्रियाकारकभावमूलकः एव सम्बन्धः। अत्र किञ्चित् जागृत्या पश्यन्तु। नव्यानां मते तु षष्ठ्याः क्रियाकारकभावमूलकत्वं नास्त्येव इति, किन्तु प्राचीनानां मते तु क्रियाकारकभावमूलक एव सम्बन्धः। अपि न षष्ठीशेषे अत्रापि इत्युक्तम्। अपि न षष्ठीशेषे इत्यस्य उदाहरणभूतस्य राज्ञः पुरुषः इत्यादौपि। इतोपि पुनः पश्यन्तु। मातुः स्मरति, सर्पिषो जानीते इत्यत्र यत्र क्रिया श्रूयते अतः तन्मूलकः क्रियाकारकभावः अत्र प्रतीयते इत्येव न। यत्र क्रिया न श्रूयते नाम राज्ञः पुरुष इत्यादौ
तत्रापि क्रियाकारकभावमूलक एव सम्बन्धः। मातुः स्मरति इत्यत्र मातुः स्मरणस्य च निमित्तनिमित्तिभावः वर्तते। सम्बन्धः मातुः स्मरति इत्यत्र निमित्तनिमित्तिभावः। विषयविषयीभावः इत्युक्तं नाम विशेषणविशेष्यभावः इत्यर्थः। एवञ्च सर्वत्रापि सम्बन्धः क्रियाकारकभावमूलक एव। सम्बन्धकारकेभ्योऽन्यः क्रियाकारकपूर्वकः श्रुतायाम् अश्रुतायां वा क्रियायाम् अविधीयते इति भर्तृहरेः वचनमपि अत्र प्रमाणं। नाम सम्बन्धः सर्वदापि क्रियाकारकभावमूलक एव भवति इत्यत्र भर्तृहरेः इदं वचनं प्रमाणं। श्रुतायां क्रियायाम् अश्रुतायां क्रियायाम् इति। श्रुतायां क्रियायाम् इत्युक्ते मातुः स्मरति इत्यत्र क्रिया श्रूयते। अश्रुतायां क्रियायाम् इत्युक्ते राज्ञः पुरुषः स्पष्टं वर्तते। मातुः स्मरति स्मरणक्रिया तत्र श्रूयते। राज्ञः पुरुषः क्रिया कापि तत्र न श्रूयते। अत्र उभयत्रापि यत्र क्रिया श्रूयते यत्र च न श्रूयते उभयत्रापि क्रियाकारकपूर्वकः नाम स्वत्वहेतुभूतदानादिक्रियाकारकपूर्वकः सम्बन्धः अत्र अस्ति इति। अयमेव अत्र विशेषः। नाम राज्ञः पुरुषः इत्युक्ते स्वस्वभावः सम्बन्धः प्रतीयते, सर्वेषाम् अनुभवः वर्तते। किन्तु सम्प्रति प्राचीनैः किमुच्यते इत्युक्ते राजा कर्ता पुरुषः सम्प्रदानम् इत्यपि तत्र उच्यते। एतावता कारकेभ्यः अन्यः नाम कर्त्रादिभ्यः अन्यः स्वस्वामिभावादिः षष्ठ्या बोध्यते। राज्ञः पुरुषः इत्यत्र द्रव्यद्वयस्य नाम राजा इत्येकं द्रव्यं पुरुषः इत्यपरं द्रव्यं द्रव्यद्वयस्य एकक्रियाकारकत्वनिमित्तकः सम्बन्धः। का सा क्रिया इत्युक्ते दानक्रिया इति अग्रे उच्यते। राजा पुरुषाय ददाति इत्यर्थः। राज्ञः पुरुषः इत्युक्ते राजा कर्ता पुरुषः सम्प्रदानम् अतएव पुरुषः कर्मकरः। राजा पुरुषाय किमर्थं ददाति इत्युक्ते सः कर्मकरः अस्ति। राज्ञः सकाशे कर्मकरः भरण्यभुक् कर्मकरः इति सेवकः अस्ति। अतएव तस्मै ददाति धनादिकं राजा। सम्प्रदानं कर्तृत्वं च कुतो न प्रतीयते तर्हि इति इदानीं शङ्का। भोः वाक्यमस्ति राज्ञः पुरुषः इति। तत्र वस्तुतः षष्ठीविभक्त्यन्तं पदं वर्तते। किन्तु भवद्भिः उच्यते पुरुषः इति प्रथमविभक्त्यन्तं पदं। राजा कर्ता भवति पुरुषः सम्प्रदानं भवति इत्युक्ते तर्हि कर्तरि प्रथमा सम्प्रदाने चतुर्थी तथा च राजा पुरुषाय इति स्यात्। किन्तु तथा न प्रतीयते इति चेत् भवदुक्तं सत्यं तव प्रश्नः समीचीनः। क्रियाकारकभावमूलक स्वस्वामित्वप्रतीतिः तदनवगमे हेतुः। यद्यपि तत्र कर्ता अस्ति राजा सम्प्रदानम् अस्ति पुरुषः किन्तु क्रियाकारकभावमूलकः यः स्वस्वामिभावसम्बन्धः अस्ति तत् प्रतीतिः तदनवगमे इत्युक्ते सम्प्रदानत्वस्य एवं कर्तृत्वस्य अनवगमे हेतुः भवति इति। ततः प्रश्नः शेषस्यापि क्रियाकारकभावमूलकत्वे कारकत्वमेवेति लभ्यते एवं सति सम्बन्धः कारकेभ्योऽन्यः इति भर्तृहरेः कथं वचनं। सम्बन्धः कारकेभ्यः अन्यः इत्युक्तं भर्तृहरेण। इदानीं भवद्भिरेव उक्तं शेषोऽपि क्रियाकारकभावमूलक एव। तर्हि कारकेभ्यः अन्यः कथं भवति इति चेत् समाधानम् उच्यते। अत्र कारकशब्देन करणादीनां ग्रहणं न तु कारकसामान्यम् इति। अतः अयं दोषः नास्ति। अत्र इतोपि प्राचीनवतम् अनुवर्तते।
अश्रूयमाणदानादिक्रिया सम्बन्धलक्षणकार्य अनुपपत्य अनुमीयमाना सन्निहिता इति तन्मुखेन समन्वयः। सिद्धस्वभावानां द्रव्याणां तां विना परस्परं सम्बन्धाभावात् क्रिया हि निःश्रयणी इव सम्बन्धं करोति। एवञ्च सम्बन्धिनोरपि अनुमीयमानक्रियानिमित्तत्वरूपं कारकत्वम् अस्ति। मातुः स्मरति इति श्रुतायां तत्र क्रिया कर्मत्वमूलकः सम्बन्धः सामीप्याद्यपि बुद्धिस्थ एकदेशाधिकरणकस्थितिक्रियाकर्तृत्व निमित्त्याद्यूह्यम्। अत्र नाम राज्ञः पुरुषः इत्यादौ सम्बन्धलक्षणकार्य अनुपपत्या अश्रूयमाणापि क्रिया अनुमीयते तन्मुखेन सम्बन्धः। अत्र पंक्तिं प्राचीनानां पंक्तिं जाग्रतया पश्यन्तु। सम्बन्धलक्षणकार्य अनुपपत्या इति नाम सम्बन्धलक्षणं कारणं सम्बन्धनिमित्तकं कार्यं किम् इत्युक्ते षष्ठीविभक्तिरेव। षष्ठीविभक्तेः अनुपपत्य अश्रूयमाणापि क्रिया अनुमीयते नाम षष्ठीविभक्तिः अस्ति चेत् क्रिया तत्र भवत्येव किन्तु न श्रूयते। तेन द्रव्याणाम् इत्युक्ते राजपुरुषादि रूपाणां द्रव्याणां तां विना क्रियां विना परस्परं सम्बन्धः एव न भवति। क्रियैव निःश्रयणी इत्युक्ते सोपान परंपरा इव सम्बन्धं करोति। नाम राजा अस्ति पुरुषः अस्ति अनयोर्द्वयोः सम्बन्धः कथम् इत्युक्ते सोपान परंपरा क्रिया एव सम्बन्धं तत्र करोति। नाम द्रव्याणि उपश्लेषयति। निःश्रेणिस्त्वधिरोहिणी इत्यमरकोश। निःश्रेणिः इत्युक्ते अधिरोहिणी। एवमेव निःश्रेणी निःश्रयणी निःश्रयणिः अधिरोहिणी इत्येवम् एते पर्यायाः अत्र भवन्ति। नाम सोपान परंपरा इति। नाम निःश्रयणी शब्दः आगतहेतोः प्रसंगात् किञ्चित् वच्मि। श्रीदेवी भागवते कश्चन श्लोकः अस्ति यथा मानुष्यं दुर्लभं प्राप्य सेविता न महेश्वरी निःश्रेणिकाग्रात् पतिता अध इत्येव विद्महे इति। नाम सोपान परंपरा कीदृशी भवति इत्युक्ते चिन्त्यताम् एकस्याः निःश्रेणिकायाः 12 सोपानानि भवन्ति इति चिन्तयामः। तत्र 11 सोपानानि केनचित् अधिरूढानि। केवलम् एकमेव सोपानम् अवशिष्टं किन्तु अकस्मात् सः पतितः। तेन 11 सोपानानि एतावता यानि अधिरूढानि अयं प्रयासः विफलो जातः। तद्रीत्या मानुष्यं जन्म प्राप्य इत्युक्ते यथा पूर्वमुक्तम् 11 तत्सदृशं भवति मानुषं जन्म। नाम महताश्रवेण मानुषं जन्म प्राप्य तद् दुर्लभम् इत्युक्तम्। तादृशं दुर्लभं मानुषं जन्म प्राप्य यदि महेश्वरी सेविता भविष्यति तदानीं तस्य मुक्तिः भविष्यति। नो चेत् मानुषं जन्म प्राप्यापि दुर्लभं मानुषं जन्म प्राप्यापि यदि महेश्वर्याः सेवा न क्रियते नाम भगवत्याः अनुग्रहः न प्राप्यते चेत् नास्तिकत्वं भवति चेत् तर्हि निःश्रेणिकाग्रात् पतिता अध इत्येव विद्महे नाम तस्य जन्म निरर्थकं। मानुषं जन्म प्राप्यापि तस्य जन्मनः ईषदपि सार्थक्यं न भवति। प्रसंगात् अत्र देवी भागवतस्थः श्लोकः उट्टङ्कितः। एवं रघुवंशे उपस्थित विमानेन तेन भक्तानुकंपिना चक्रे त्रिदिवनिःश्रेणिः सरयूरनुयायिनाम्। अत्रापि त्रिदिवनिःश्रेणिः नाम सोपान परंपरा इत्यस्मिन् अर्थे
क्वचित् ग्रन्थेषु प्रयोगः अस्ति इति सूचनार्थमिदम्। इत्थं राज्ञः पुरुषः इत्यादौ सम्बन्धस्य उपपत्तये आवश्यकत्वं सिद्धम्, अर्थात् सम्बन्धस्य क्रियाकारकभावमूलकत्वं सिद्धम्। मातुः स्मरति इत्यादौ श्रुतायां क्रियाकारकपूरकः सम्बन्धः अस्ति एव। वृक्षस्य शाखाः इति वर्तते, अत्रापि क्रिया केवलं राज्ञः पुरुषः इत्यत्र नास्ति, वृक्षस्य शाखाः अत्रापि काचन क्रिया अस्ति। यथा राज्ञः पुरुषः इत्युक्ते दानक्रिया, नाम स्थितिक्रिया अत्र वर्तते वृक्षस्य शाखाः इत्यत्र। एवं पितुः पुत्रः इत्यत्र जननक्रिया वर्तते। अनया रीत्या यत्र यत्र षष्ठी विभक्तिः श्रूयते तत्र सर्वत्रापि क्रियायाः प्रतीतिः भवत्येव। सा क्रिया एव तेषां द्रव्याणां सोपानपरम्परा निःश्रयणी इव भवति इति। अत एव पर्वतस्य वृक्षाः इति न, वृक्षपर्वतयोः आधाराधेयभावमूलकसम्बन्धाभावात् संयोगो हि आधाराधेयभावमूलकः विपरीतं तस्यैव तन्मूलकत्वात्। सम्बन्धः पुनरपि उच्यते, सम्बन्धः क्रियाकारकभावमूलक एव, अत एव पर्वतस्य वृक्षाः इति न। कथमित्युक्ते राजपुरुषयोः दानक्रियामादाय प्रथमं क्रियाकारकभावः सिद्धः। अत्र जाग्रते श्रूयतां, राजपुरुषयोः नाम राज्ञः पुरुषस्य च दानक्रियामादाय प्रथमं क्रियाकारकभावमूलकः सम्बन्धः सिद्धः। नाम राजा कर्ता पुरुषः सम्प्रदानं तम् उपजीव्य स्वस्वामिभावः सम्पन्नः। आदौ क्रियाकारकभावमूलकः सम्बन्धः सिद्धः, तम् आश्रित्य स्वस्वामिभावः सम्पन्नः। पर्वते वृक्षाः इत्यत्र किं जातं? सत्ताक्रियामादाय, सप्तमी अत्र कारकविभक्तिः, तम् उपजीव्य सम्बन्धान्तरं नास्ति। अतः न तत्र षष्ठी, किन्तु पर्वते वृक्षाः इत्येव तत्र भवति, पर्वतस्य वृक्षाः इति नैव भवति। यद्यपि अत्र वृक्षपर्वतयोः संयोगः अस्ति, किन्तु अत्र जाग्रते श्रूयतां संयोगः सम्बन्धः अस्ति किल इति चेत् सः संयोगः आधाराधेयभावमूलकः नास्ति, किन्तु विपरीतम् इत्युक्ते व्यत्यस्तम्। आधाराधेयभाव एव संयोगमूलकः। अत्र एतावत् पाठस्य सारः अस्ति। ध्रुवमपाये पादानम् इत्यतः आरभ्य भवः प्रभवः इति सूत्रं यावत् अष्टानाम् अपादानसंज्ञाविधायकानां सूत्राणां विचारः तत्र कृतः। तत्र प्रायः किं ध्रुवोपाये अपादानमिति सूत्रेण सिद्धे इतराणि सर्वाणि सप्तसूत्राणि, तथा ल्यब्लोपे कर्मणि अधिकरणे चेति चत्वारि वार्तिकानि च निराकृता प्रत्याख्यातानि इति उक्तम् अतीतपाठस्य विषये। अस्मिन् पाठे राज्ञः पुरुष इत्यादौ षष्ठ्या स्वस्वामिभावप्रतीतिः भवति इति, एकशतं षष्ठ्यर्थाः इति, स्वस्वामिभावादिः सर्वोऽपि सम्बन्धः क्रियाकारकसम्बन्धमूलक एव इति, अतः क्रियाकारकभावसम्बन्धोऽपि षष्ठ्यर्थः इत्यादिना प्राचीनानां मतं तत्र प्रदर्शितम्। अतः स्वस्वामिभावादिः इत्यादयः ये सम्बन्धाः भवन्ति ते सर्वेपि क्रियाकारकभावमूलका एव। अत एव राजा कर्ता पुरुषः सम्प्रदानमित्यर्थः। तत्र वाक्यपदीयप्रामाण्यम् इत्यादयः विषयाः अस्मिन् पाठे प्रस्तुताः इति शम्।